षट्पञ्चाशः सर्गः उपविष्टास्तु ते सर्वे प्रायं गिरिस्थले हरयो गृद्रराजश्च तं देशमुपचक्रमे सम्पातिरणामनाम्ना नाम तु विचिरजीवीविहङ्गमः भ्राता जटायुषः श्रीमान् विख्यातबलपौरुषः कन्दरादभिनिष्क्रम्य स विन्ध्यस्य मा गिरेः उपविष्टान् हरिन् दृष्ट्वा हृष्टात्मा गिरमब्रवीत् विधि किल नरं लोके वर्तते यथायं विहितो भक्ष्यश्चिरान्मह्यमुपागतः परम्पराणां भक्षिष्ये वाणराणामृतमृतम् अवा उवाचैतध्वचः पक्षे तान्निरीक्ष्य प्लवङ्गमान् तस्य तद्वचनं श्रुत्वा भक्ष्यलुब्धस्य पक्षिणः सीता हनोमतमथाब्रवीत् साक्षाद्वैव स्वतो यमः इमं देशमनुप्राप्तो वणराणां विपत्तये रामस्य न कृतं कार्यं न कृतं राजशासनम् हरेनामियमज्ञाता विपत्तिः सहसा गता वैदेह्या प्रियकामेन कृतं कर्म जटायुषा रुद्रराजेन यत्तत्र श्रुतं बस्तदशेषतः तथा सर्वाणि भूतानि तिर्यग्योणिगतान्यपि प्रियं कुर्वन्ति रामस्य त्यक्त्वा प्राणान्यथा वयम् अन्योन्यमुपकुर्वन्ति स्नेहकारुण्ययन्त्रिताः ततस्तस्योपकारार्थं त्यजतात्मानमात्मना प्रियं हि रामस्य धर्मज्ञेन जटायुषा राघवार्थे परिश्रान्ता वयम् सन्त्यक्तजीविताः कान्ताराणी प्रपन्ना स्म न च पश्याम मैथिलीं स घृद्रराजस्तु रावणेन हतोरणे मुक्तश्च सुग्रीवभ्यात् मुक्तश्च सुग्रीवभयात् ततश्च परमां गतिं जटायुषो विनाशेन राज्ञो दशरथस्य च हाराणेन च वैदेह्याः हा संशयं हरयो गताः रामलक्ष्मणयोर्वासम् अरण्ये सह सीतया राघवस्य च बाणेन वालिनश्च तथा वदः रामकोपादशेषाणाम् रक्षसां च तथावधम् वरदानिन इदं च विकृतं कृतम् तद सुखमनुकीर्तितं बचो भुवि पतितांश्च निरीक्ष्य वानरान् भृषचकितमतिर्महामतिः कृपणमुदाहृतवान् स घृध्रराजः तत्तु श्रुत्वा तथा वाक्यम् अङ्गदस्य मुखोद्गतम् वचनं गृध्रस्तिक्ष्णतुण्डो महास्वनः कोऽयङ्गिराघोषयति प्राणैः प्रियतरस्य मे जटायुषो वधं भ्रातुः कम्पयन्निव मे मनः कथमासीज्जनस्थाने युद्धं राक्षसगृध्रयोः नामधेयमिदं भ्रातुश्चिरस्याद्यमया श्रुतम् इच्छेयं गिरेदुर्गा भवद्भिरवतारितुं यवियसो गुणज्ञस्य श्लाघनीयस्य विक्रमैः अतिदीर्घस्य कालस्य परितुष्टोऽस्मि कीर्तवान् कीर्तनात् तदिचयमहं श्रोतुं विनाशं वानरर्षभाः भ्रातुर्जटायुषस्तस्य जनस्थाननिवासिनः तस्यैव च मम भ्रातुः सखादशरथकथम् यस्य रामप्रियपुत्रो ज्येष्ठो गुरुजनप्रियः सूर्यांशुदग्धपक्षत्वान्न शक्नोमि सर्पितुम् इच्छेयं पर्वतादस्मात् अवतर्तो इत्याशे इत्याशि श्रीमद् रामायणे वाल्मीकि अभिकाव्ये किष्किन्धाकाण्डे षट्पञ्चाशः सर्गः